श्रीगुरुभ्यो नमः। हरिः ओम्। पान्त्वस्मान् पुरुहूतवैरिबलवन् मातङ्गमाद्यद्घटा कुम्भोच्चाद्रिविपाटनादिकपटुप्रत्येकवज्रायिताः श्रीमत्कण्ठीरवास्य प्रततसुनखरादारितारातिदूर प्रध्वस्तध्वान्तशान्त प्रविततमनसा भावितानाकिवृन्दैः लक्ष्मीकान्तसमन्ततोऽपि कलयन् नैवेशितुस्ते समम् पश्याम्युत्तमवस्तु दूरतरतो पास्तं रसो योष्टमः यद्रोषोत्करदक्षनेत्रकुटिल प्रान्तोत्थिताग्निस्फुरत् खद्योतोपमविस्फुलिङ्गभसिता ब्रह्मेशशक्रोत्कराः। हरिः ओम्। श्रीमद्विष्णुङ्घ्रिनिष्ठा अतिगुणगुरुतमः श्रीमदानन्दतीर्थ त्रैलोक्याचार्यपादोज्ज्वलजलजलसत् पांसवोऽस्मान् पुनन्तु। वाचाम्यत्र प्रणेत्री त्रिभुवनमहिता शारदा शारदेन्दु ज्योत्स्ना भद्रस्मितश्री धवलितककुभा प्रेमभारम्बभारा उत्कण्ठा कुण्ठकोला हलजवविदिता जस्रसेवानुरुद्ध प्राज्ञात्मज्ञानदूतां धतमससुमनो मौलिरत्नावलीनां भक्त्युद्रेकावगाढ प्रघटनसघटात् कारसङ्घर्ष्यमाण प्रान्तप्राग्राङ्घ्रिपीठोत्थितकनकरजः पिञ्जरारञ्जिताशाः जन्माधिव्याध्युपाधि प्रतिहतिविरहप्रापकाणां गुणानाम् अग्र्याणाम् अर्पकाणां चिरमुदितचिदा नन्दसन्दोहदानाम् एतेषामेष प्रमुषितमनसां द्वेषिणां दूषकाणां दैत्यानामर्तिमन्धे तमसि विदधतां संस्तवेनास्मि शक्तः। अस्याविष्कर्तुकामं कलिमलकलुषेऽस्मिन् जने ज्ञानमार्गं वन्द्यं चन्द्रेन्द्ररुद्र द्युमणिफणिवयो नायकाद्यैर्यहाद्य मध्वाख्यं मन्त्रसिद्धं किमुत कृतवतो मारुतस्यावतारं पातारं पारमेष्ठ्यं पदमपविपदः प्राप्तुरापन्नपुंसाम् उद्यद्विद्युत्प्रचण्डां निजरुचिनिकरव्याप्तलोकावकाशो बिभ्रद्भीमो भुजेयो भ्युदितदिनकराभाङ्गदाढ्यप्रकाण्डे वीर्योद्धार्यां गदाग्र्याम् अयमिह सुमतिं वायुदेवो विदध्यात् अध्यात्मज्ञाननेता यतिवरमहितो भूमिभूषामणिर्मे संसारोत्तापनित्योपशमदसदय स्नेहः साम्बुपूर प्रोद्यद्विद्यानवद्य द्युतिमणिकिरणश्रेणिसम्पूरिताशः
श्रीवत्साङ्काधिवासो चिततरसरळ श्रीमदानन्दतीर्थ क्षीराम्भोधिर्विभिन्द्यात् भवदनभिमतं भूरि मे भूतिहेतुः मूर्धन्ये शोञ्जलिर्मे दृढतरमिहते बध्यते बन्धपाश क्षेत्रे धात्रे सुखानां भजति भुवि भविष्यत् विधात्रे द्युभर्त्रे अत्यन्तं सन्ततं त्वं प्रदिशपदयुगे हन्त सन्तापभाजाम् अस्माकं भक्तिमेकां भगवत उत ते माधवस्याथवायोः साभ्रोष्टाभीषुशुभ्र प्रभमभयनभो भूरि भूभृद्विभूति भ्राजिष्णुर्भूर्रुभूणां भवनमपि विभो भेदि बभ्रे बभूवे येन भ्रू विभ्रमस्ते भ्रमयतु सुभृशं बभ्रुवद्दुर्भृताशान् भ्रान्तिर्भेदावभास स्त्वितिभयमभिभूर्भोक्ष्यत मायि भिक्षून् एमुं भावं भजन्ते सुरमुखसुजनाराधितन्ते तृतीयं भासन्ते भासुरैस्ते सहचरचलितैश्चामरैश्चारुवेशाः वैकुण्ठे कण्ठलग्न स्थिरशुचिविलसत्कान्तितारुण्यलीला लावण्यापूर्णकान्ता कुचभरसुलभाश्लेष सम्मोदसान्द्राः आनन्दान्मन्दमन्दा ददति हिमरुतः कुन्दमन्दारनन्द्या वर्तामोदान्दधाना मृदपदमुदितोद्गीतकैः सुन्दरीणाम् वृन्दैरावन्द्यमुक्तेन्द्वहिमगुमदना हीन्द्रदेवेन्द्रसेव्ये मौकुन्दे मन्दिरेऽस्मिन् अविरतमुदयन् मोदिनान् देवदेवा उत्तप्तात्त्वित्कटत्विट् प्रकटकटकटध्वानसङ्घट्टनोद्यत् विद्युद्व्यूढस्फुलिङ्ग प्रकरविकरणोत् क्वाथिते बाधिताङ्गान् उद्गाढं पात्यमाना तमसि ततयितः किङ्करैः पङ्किलेते पङ्क्तिर्ग्राम्णां गरिम्णा ग्लपयति भवद्वेषिणो विद्वदाद्या अस्मिन्नस्मद्गुरूणां हरिचरणचिरध्यानसन्मङ्गलानां युष्माकं पार्श्वभूमिं धृतरणरणिक स्वर्गिसेव्यां प्रपन्नः यस्तोदास्ते सास्ते अधिभवसुलभ क्लेशनिर्मोकमस्त प्रायानन्दं कथञ्चिन् नवसति सततं पञ्चकष्टेति कष्टे क्षुत्क्षामान् रूक्षरक्षो रदखरनखर क्षुण्णविक्षोभिताक्षान् आमज्ञानन्धकूपे क्षुरमुखमुखरैः पक्षिभिर्विक्षताङ्गान् पूयासृङ्मूत्रविष्ठा कृमिकुलकलिले तत्क्षणक्षिप्तशक्त्याद्यस्त्रौ रातार्दितां स्वद्विष उपजिहते वज्रकल्पाजलूकाः मातरमे मातरिष्वन् पितरतुलगुरो भ्रातरिष्टाप्तबन्धो स्वामिन् सर्वान्तरात्मन् अजरजरयितः
जन्ममृत्यामयानां गोविन्दे देहि भक्तिं भवति च भगवन् ऊर्जितां निर्निमित्तां निर्व्याजां निश्चलां सद्गुणगणबृहतीं शाश्वतीं आशुदेवा विष्णोरत्युत्तमत्वात् अखिलगुणगणैः तत्र भक्तिं गरिष्ठां संश्लिष्टे श्रीधराभ्याम् अमुमथ परिवारात्मना सेवकेषु यः सन्धत्ते विरिञ्च श्वसन विहगपानन्तरुद्रेन्द्रपूर्वे स्वाध्यायं स्तारतम्यं स्फुटमवति सदा वायुरस्मद्गुरुस्तम् तत्त्वज्ञानमुक्तिभाजः सुखयसि गुरो योग्यता तारतम्यात् आधत्से मिश्रबुद्धीन् त्रिधिव निरयभू गोचरान् नित्यबद्धान् तामिश्रान्धाधिकाख्ये तमसि सुबलं दुःखयस्यन्यथा ज्ञान् विष्णोराज्ञाभिरित्थं श्रुतिशतमितिहासादिचाकर्णयामः वन्देऽहं तं हनुमान् इति महितमहापौरुषो बाहुशाली ख्यातस्तेऽग्र्योऽवतारः सहित इह बहुब्रह्मचर्यादि धर्मैः सस्नेहानां सहस्वान् अहरहरहितं निर्दहन् देहभाजाम् अम्हो मोहापहोयः स्पृहयति महतीं भक्तिमद्यापि रामे प्राक्पञ्चाशत्सहस्रैः व्यवहितममितं योजनैः पर्वतं त्वं यावत् सञ्जीवनाद्यौषधनिधिमधिक प्राणलङ्कामनैषीः अद्राक्षीदुत्पतं तं ततवुत गिरिमुत्पाटयन्तं गृहीत्वा यान्तं खे राघवाङ्घ्रौ प्रणतमपि तदैकक्षणे त्वां हि लोकः क्षिप्तपश्चात् सलीलं शतमतुलमते योजनानां सवुच्च स्थावद्विस्तारवांश्चाप्युपललव इव व्यग्रबुद्ध्या त्वयातः स्वस्थानस्थितातिस्थिरशकलशिला जालसंश्लेषनष्टच्छेदाङ्कप्रागिवाभूत् कपिवरवपुषस्ते नमः कौशलाय दृष्ट्वा दुष्टाधिपोरः स्फुटितकनकसद्वरमगृष्टास्थिकूटं निष्पिष्टं हाटकाद्रि प्रकटतटतटाकातिशङ्को जनोऽभूत् येनाजौ रावणारि प्रियनटनपटुः मुष्टिरिष्टं प्रदेष्टुं किन्नेष्टे मे सतेष्ट पदकटकतटित्कोटिभामृष्टकाष्ठः देव्या देशप्रणीति द्रहिणहरवरावध्यरक्षो विघात ध्यासेवोद्यद्रयार्धः सह भुजमकरोत् रामनामा मुकुन्दः दुष्प्रापे पारमेष्टे करतलमतुलं मूर्ध्नि विन्यस्य धन्यं तन्वन्भूय प्रभूत प्रणय विकसिताब्जे क्षणस्त्वेक्षमाणः जघ्ने निघ्नेन विघ्नो बहुलबलबकध्वंसनात् येन शोचत् विप्रानुक्रोशपाशैः असुविधृतिसुखस्यैकचक्राजनानां
तस्मै ते देव कुर्मः कुरुकुलपतये कर्मणा च प्रणामान् किर्मीरं दुर्मतीनां प्रथममत च यो नरमण निर्ममाथा निर्मृत्नन्नत्ययत्नं विजरवरजरासन्धकायास्ति सन्धीन् युद्धे त्वं सत्वरेव पशुमिव दमयन् विष्णुपक्षद्विडीशं यावत् प्रत्यक्षभूतं निखिलमकभुजं तर्पयामासितासौ तावत्यायोजितृप्त्या किमु वद भगवन् राजसूयाश्वमेधे क्ष्वेणाक्षीणाट्टहासं तवरणमरिहन्नुद्गदोद्दामबाहो बक्वक्षोहिण्यनीक क्षपणसुनिपुणं यस्य सर्वोत्तमस्य शुश्रूषार्थं च कर्थ स्वयमयमिह संवक्तुमानन्दतीर्थ श्रीमन्नामन् समर्थः त्वमपि युवयोः पादपद्मं प्रपद्ये दृक्यन्तीं हृद्रोहं मां धृतमलिलबलात् द्रावयन्तीमवीद्य निद्रां विद्राव्य सद्यो रचनपटुमथा पाद्यविद्यासमुद्रा वाग्देवी सा सुविद्या द्रविणदविदिता द्रौपदी रुद्रपत्न्यात् उद्रिक्ता द्रागभद्रात् रहयतु दयिता पूर्वभीमाग्नयाते याभ्यां शुश्रूषराशिः कुरुकुलजनने क्षत्रविप्रोदिताभ्यां ब्रह्मभ्यां ब्रह्मिताभ्यां चितिसुखवपुषा कृष्णनामास्पदाभ्यां निर्भेदाभ्यां विशेषात् द्विवचनविषयाभ्यामुभाभ्याममूभ्यां तुभ्यं च क्षेमदेभ्यः सरसिजविलसल्लोचनेभ्यो नमोऽस्तु गच्छन् सौगन्धिकार्थं पथिसानुमतः पुच्छमच्छस्य भीमः प्रोद्धर्तुं नाशकत्स त्वमुमुरुवपुषा भीषयामास चेति पूर्णज्ञानौजसोस्ते गुरुतमवपुषोः श्रीमदानन्दतीर्थ क्रीडामात्रं तदेतत् प्रमददसुधियां मोहकद्वेषभाजाम् बह्वीकोटिरटीकः कुटिलकटुमतीन् उत्कटाटोपकोपान् द्राक्षत्वं सत्वरत्वाच्चरणदगदया पोथयामासिथारीन् उन्मत्या तथ्यमित्या त्ववचनवचनादुत्पतस्तां स्ततान्यान् प्रायच्च स्वप्रियायै प्रियतमकुसुमं प्राणतस्मै नमस्ते देहादुत्क्रामितानाम् अधिपतिरसताम् अक्रमाद्वक्रबुद्धिः क्रुद्धक्रोधैकवश्यः कृमिरिव मणिमान् दुष्कृति निष्क्रियार्थं चक्रे भूचक्रमेत्य क्रकचमिव सतां चेतसः कट्टशास्त्रं दुस्तर्कं चक्रपाणेः गुणगणविरहं जीवतां चाधिकृत्य तद्दुष्प्रेक्षानुसारात् कतिपयकुनरैरादृतोऽन्यैर्विसृष्टो ब्रह्माहं निर्गुणोऽहं विततमिदमिति ख्येशपाषण्डवादः तद्युक्त्या भासजाल प्रसरविशतरुद्दाहदक्षप्रमाण ज्वालामालाधराग्निः पवन विजयते देवतारस्तृतीयः
आक्रोशन्तो निराशा भयभरविवशस्वाशयाश्चिन्नदर्पाः वाशन्तो देशनाशस्त्विति बत कुदयां नाशमाशादशाशु धावन्तो श्लीलशीला विततशपथ शापा शिवा शान्तशौर्याः त्वद्व्याख्या सिंहनादे सपदि ददृशिरे मायि गोमायवस्ते त्रिष्वप्येवावतारेश्वरिभिरपगृणं हिंसितो निर्विकारः सर्वज्ञः सर्वशक्तिः सकलगुणगणा पूर्णरूपप्रगल्भः सच्चः सच्चन्दमृत्युः सुखयसि सुजनं देवकिं चित्रमत्र त्राता यस्य त्रिधाम जगदुतवशगं किङ्कराः शङ्कराद्याः उद्यन्मन्दस्मितश्री मृदुमधुमधुरालापपीयूषधारा पूरासेकोपशान्त सुखसुजनमनोलोचना पीयमानम् सन्द्रक्खे सुन्दरं सं दुहदियमहदानन्दमानन्दतीर्थ श्रीमद्वक्त्रेन्दुबिम्बं दुरितनुदुदितं नित्यदाङ्कदानु प्राचीनाचीर्णपुण्योच्चयचतुरतरा चारतश्चारुचित्तान् अत्युच्चां रोचयन्तीं श्रुतिचितवचनां श्रावकाश्चोद्यचुञ्चून् व्याख्यामुत्कातदुःखां चिरमुचितमहाचार्यचिन्तारतांस्ते चित्रां सच्चास्त्रकर्त चरणपरिचरां श्रावयास्मांश्च किञ्चित् पीठे रत्नोपक्लृप्ते रुचिररुचिमणिर्ज्योतिषा सन्निषण्णं ब्रह्माणं भाविनं त्वां ज्वलति निजपदे वैदिकाद्या हि विद्याः सेवन्ते मूर्तिमत्यः सुचरितचरितं भाति गन्धर्वगीतं प्रत्येकं देवसंसत् स्वपि तव भगवन्नर्तितद्यो वधूषु अनुक्रोशैरजस्रं जनिमृतिनरयादूर्मिमालाविलेऽस्मिन् संसाराब्धौ निमग्नां चरणमचरणानिच्छतो वीक्ष्य जन्तून् युष्माभिप्रार्थितः सन् जलनिधिशयनः सत्यवत्यां महर्षेः व्यक्तश्चिन्मात्रमूर्तिः न खलु भगवतः प्राकृतो जातु देहः अस्तव्यस्तं समस्त श्रुतिगतमधमैरत्नपूगं यथान्दैः अर्थं लोकोपकृत्यै गुणगणनिलयः सूत्रयामास कृत्स्नम् योऽसौ व्यासाभिधानस्तमः महरः भक्तितस्त्वत्प्रसादात् सद्यो विद्योपलब्ध्यै गुरुतमम गुरुं देवदेवं नमामि आज्ञामन्यैरधार्यां शिरसि परिसरद्रश्मिकोटीरकोटौ कृष्णश्चाक्लिष्टकर्मा दददनुसरणादर्थितो देवसङ्घैः भूमावागत्य भूमन् असुकरमकरोः ब्रह्मसूत्रस्य भाष्यं दुर्भाष्यं यस्य दस्योः मणिमतमुदितं वेदसद्युक्तिभिस्त्वं भूत्वा क्षेत्रे विशुद्धे द्विजगणनिलये रूप्यपीठाभिधाने तत्रापि ब्रह्मजातिस्त्रिभुवनविशदे मध्यगेहाख्यगेः पारिव्राज्याधिराजः पुनरपि बदरीं प्राप्य कृष्णं च नत्वा कृत्वा भाष्याणि सम्यक् व्यतनुत च भवान् भारतार्थप्रकाशम्
वन्दे तन्त्वासु पूर्ण प्रमतिमनुदिना सेवितं देववृन्दैः वन्दे वन्दारुमीचे श्रियवुतनियतं श्रीमदानन्दतीर्थम् वन्दे मन्दाकिनीसत् सरितमलजलासेकसाधिक्यसङ्गम् वन्देऽहं देवभक्त्या भवभयदानं सज्जनान् मोदयन्तम् सुब्रह्मण्याख्यसूरेः सुत इति सुभृशं केशवानन्दतीर्थ श्रीमत्पादाब्जभक्तः स्तुतिमकृतहरेः वायुदेवस्य चास्य तत्पादार्चादरेण ग्रथितपदलसन्मालया त्वेतया ये सम्राध्यामूनमन्ति प्रततमतिगुणा मुक्तिमेते व्रजन्ति ॐ पान्त्वस्मान् पुरुहूतवैरिबलवन् मातङ्गमाद्यद्घटा कुम्भोच्चाद्रिविपाटनाधिकपटु प्रत्येकवज्रायिताः श्रीमत्कण्ठीरवास्य प्रततसुनकरादारितारातिदूर प्रध्वस्तध्वान्तशान्त प्रविततमनसा भावितानाकिवृन्दैः लक्ष्मीकान्तसमन्ततोऽपि कलयन् नैवेशितुस्ते समम् पश्याम्युत्तमवस्तु दूरतरतो पास्तं रसो योष्टमः यद्रोषोत्कर दक्षनेत्रकुटिलप्रान्तोत्थिताग्निस्फुरत् खद्योतोपम विस्फुलिङ्गभसिता ब्रह्मेजचक्रोत्कराः हरिः ॐ श्रीकृष्णार्पणमस्तु।